अथ 43 सर्गः। युध्यताम् तु ततस्तेषाम् वानराणाम् महात्मनाम् रक्षसाम् सम्बभूवाथ बलरोषः सुदारुणः। ते हयैः काञ्चनापीडैर्गजैश्चाग्निशिखोपमैः रथैश्चादित्यसङ्काशैः कवचैश्च मनोरमैः निर्ययूराक्षसा वीरा नादयन्तो दिशो दश। राक्षसा भीमकर्माणो रावणस्य जयैषिणः वानराणामपि च मूर्बृहती जयमिच्छताम्। अभ्यधावतताम् सेनाम् रक्षसाम् घोरकर्मणाम् एतस्मिन्नन्तरे तेषामन्योन्यमभिधावताम्। रक्षसाम् वानराणाम् च द्वन्द्वयुद्धमवर्तत। अङ्गदेनेन्द्रजित्सार्धम् वालिपुत्रेण राक्षसः अयुध्यत महातेजास्त्र्यम्बकेन यथान्धकः। प्रजङ्घेन च सम्पातिर्नित्यम् दुर्धर्षणो रणे जम्बुमालिनमारब्धो हनूमानपि वानरः। सङ्गतस्तु महाक्रोधो राक्षसो रावणानुजः समरे तीक्ष्णवेगेन शत्रुघ्नेन विभीषणः। तपनेन गजः सार्धम् राक्षसेन महाबलः निकुम्भेन महातेजा नीलोऽपि समयुध्यत। वानरेन्द्रस्तु सुग्रीवः प्रघसेन सुसङ्गतः सङ्गतः समरे श्रीमान् विरूपाक्षेण लक्ष्मणः। अग्निकेतुः सुदुर्धर्षो रश्मिकेतुश्च राक्षसः सुप्तघ्नो यज्ञकोपश्च रामेण सह सङ्गताः। वज्रमुष्टिश्च मैन्देन द्विविदेनाशनिप्रभः राक्षसाभ्याम् सुघोराभ्याम् कपिमुख्यौ समागतौ। वीरः प्रतपनो घोरो राक्षसो रणदुर्धरः समरे तीक्ष्णवेगेन नलेन समयुध्यत। धर्मस्य पुत्रो बलवान् सुषेण इति विश्रुतः स विद्युन्मालिना सार्धमयुध्यत महाकपिः। वानराश्चापरे घोरा राक्षसैरपरैः सह द्वन्द्वम् समीयुः सहसा युद्ध्वा च बहुभिः सह। तत्रासीत् सुमहद्युद्धम् तुमुलम् रोमहर्षणम् रक्षसाम् वानराणाम् च वीराणाम् जयमिच्छताम्। हरिराक्षसदेहेभ्यः प्रभूताः केशशाद्बलाः शरीरसङ्घाटवहाः प्रशुश्रुशोणितापगाः। आजघानेन्द्रजित्क्रुद्धो वज्रेणेव शतक्रतुः अङ्गदम् गदया वीरम् शत्रुसैन्यविदारणम्। तस्य काञ्चन चित्राङ्गम् रथम् साश्वम् ससारथिम् जघानगदया श्रीमानङ्गदो वेगवान् हरिः। सम्पातिस्तु प्रजङ्घेन त्रिभिर्बाणैः समाहतः निजघानाश्वकर्णेन प्रजङ्घम् रणमूर्धनि। जम्बुमालीरथस्थस्तु रथशक्त्या महाबलः बिभेदसमरे क्रुद्धो हनूमन्तम् स्तनान्तरे। तस्य तम् रथमास्थाय हनूमान् मारुतात्मजः प्रममाथतलेनाशु सह तेनैव रक्षसा। नदन् प्रतपनो घोरो नलम् सोऽभ्यनुधावत। नलः प्रतपनस्याशु पातयामास चक्षुषी भिन्नगात्रः शरैस्तीक्ष्णैः क्षिप्रहस्तेन रक्षसा। ग्रसन्तमिव सैन्यानि प्रघसम् वानराधिपः सुग्रीवः सप्तपर्णेन निजघानजवेन च प्रपीड्य शरवर्षेण राक्षसम् भीमदर्शनम्। निजघानविरूपाक्षम् शरेणैकेन लक्ष्मणः अग्निकेतुश्च दुर्धर्षो रश्मिकेतुश्च राक्षसः सुप्तघ्नो यज्ञकोपश्च रामम् निर्बिभिदुः शरैः। तेषाम् चतुर्णाम् रामस्तु शिरांसि समरे शरैः क्रुद्धश्चतुर्भिश्चिच्छेदघोरैरग्निशिखोपमैः। वज्रमुष्टिस्तु मैन्देन मुष्टिना निहतो रणे पपातसरथः साश्वः सुराट्ट इव भूतले। निकुम्भस्तु रणे नीलम् नीलाञ्जनचयप्रभम् निर्बिभेदशरैस्तीक्ष्णैः करैर्मेघमिवांशुमान्। पुनः शरशतेनाथ क्षिप्रहस्तो निशाचरः बिभेदसमरे नीलम् निकुम्भः प्रजहास च। तस्यैव रथचक्रेण नीलो विष्णुरिवाहवे शिरश्चिच्छेदसमरे निकुम्भस्य च सारथेः
वज्राशनि समस्पर्शो द्विविदोऽप्यशनि प्रभम् जघानगिरिशृङ्गेण मिषताम् सर्वरक्षसाम् द्विविदम् वानरेन्द्रम् तु द्रुमयोधिनमाहवे शरैरशनि सङ्काशैः सविव्याधाशनि प्रभः सशरैरभिविद्धाङ्गो द्विविदः क्रोधमूर्च्छितः सालेन सरथम् साश्वम् निजघानाशनि प्रभम् विद्युन्मालीरथस्थस्थु शरैः काञ्चनभूषणैः सुषेणम् ताडयामास ननाद च मुहुर्मुहुः तम् रथस्थमथो दृष्ट्वा सुषेणो वानरोत्तमः गिरिशृङ्गेण महता रथमाशुन्यपातयत् लाघवेन तु संयुक्तो विद्युन्माली निशाचरः अपक्रम्य रथात्तूर्णम् गदापाणिः क्षितौ स्थितः ततः क्रोधसमाविष्टः सुषेणो हरिपुङ्गवः शिलाम् सुमहतीम् गृह्य निशाचरमभिद्रवत् तमापतन्तम् गदया विद्युन्माली निशाचरः वक्षस्यभिजघानाशु सुषेणम् हरिपुङ्गवम् गदाप्रहारम् तम् घोरमचिन्त्य प्लवगोत्तमः ताम् तूष्णीम् पातयामास तस्योरसि महामृधे शिलाप्रहाराभिहतो विद्युन्माली निशाचरः निष्पिष्टहृदयो भूमौ गतासुर्निपपातः एवम् तैर्वानरैः शूरैः शूरास्ते रजनीचराः द्वन्द्वे विमथितास्तत्र दैत्या इव दिवौकसैः भल्लैश्चान्यैर्गदाभिश्च शक्तितोमरसायकैः अपविद्धैश्चापि रथैस्तथा साङ्ग्रामिकैर्हयैः निहतैः कुञ्जरैर्मत्तैस्तथा वानरराक्षसैः चक्राक्षयुगदण्डैश्च भग्नैर्धरणिसंश्रितैः बभूवायोधनम् घोरम् गोमायुगणसेवितम् कबन्धानि समुत्पेतुर्दिक्षु वानररक्षसाम् विमर्देतु मूले तस्मिन् देवासुरर्णोपमे निहन्यमाना हरिपुङ्गवैस्तदा निशाचराः शोणितगन्धमूर्च्छिताः पुनः सुयुद्धम् तरसा समाश्रिता दिवाकरस्यास्तमयाभिकाङ्क्षिणः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 43 सर्गः।